ओम नमो भगवते वासुदेवाय। दशमस्कन्धः अथैकोननवतितमोऽध्यायः। श्रीशुक उवाच। सरस्वत्यास्तटे राजन् नृषयः सत्रमासत। वितर्कः समभूतेषां त्रिष्वधीशेषु को महान्। तस्य जिज्ञासया ते वै भृगुं ब्रह्मसुतं नृप। तज्ज्ञप्त्यै प्रेषयामासुः सोऽभ्यगाद् ब्रह्मणः सभां। न तस्मै प्रौहणं स्तोत्रं चक्रे सत्त्वपरीक्षया। तस्मै चुक्रोध भगवान् प्रज्वलन् स्वेन तेजसा। स आत्मन्युत्थितं मन्यु मात्मजायात्मना प्रभुः। अशीषमद्यथा वह्निं स्वयोन्यावारिणात्मभूः। ततः कैलासमगमत् शतं देवो महेश्वरः। परिरब्धुं समारेभे उत्थाय भ्रातरं मुदा। नैच्छत्वमस्युत्पथग इति देवश्चुकोपः। शूलमुद्यम्य तं हन्तु मारेभे तिग्मलोचनः। पतित्वा पादयोर्देवी सान्त्वयामास तं गिरा। अथो जगाम वैकुण्ठं यत्र देवो जनार्दनः। शयानं श्रिय उत्सङ्गे पदावक्षस्य ताडयत्। तत उत्थाय भगवान् सह लक्ष्म्या सतां गतिः। स्वतल्पादवरुह्याथ ननाम शिरसा मुनिम्। आहते स्वागतं ब्रह्मन् निषीदात्रासने क्षणम्। अजानतामागतान् वः क्षन्तुमर्हथ नः प्रभो। अतीव कोमलौ तात चरणौ ते महामुने। इत्युक्त्वा विप्रचरणौ मर्दयन् स्वेन पाणिना। पुनीहि सह लोकं मां लोकपालांश्च मद्गतान्। पादोदकेन भवतस्तीर्थानां तीर्थकारिणाम्। अद्याहं भगवन् लक्ष्म्याम् आसमेकान्तभाजनं। वत्स्यत्युरसि मे भूतिर्भवत्पादहताङ्घसः। श्रीशुक उवाच। एवं ब्रुवाणे वैकुण्ठे भृगुस्तन्मन्द्रया गिरा। निर्वृतस्तर्पितस्तूष्णीं भक्त्युत्कण्ठोऽश्रुलोचनः। पुनश्च सत्रमाव्रज्य मुनीनां ब्रह्मवादिनां। स्वानुभूतमशेषेण राजन् भृगुरवर्णयत्। तन्निशम्याथ मुनयो विस्मितामुक्तसंशयाः। भूयांसं श्रद्धधुर्विष्णुं यतः शान्तिर्यतो भयं। धर्मः साक्षाद्यतो ज्ञानं वैराग्यं च तदन्वितम्। ऐश्वर्यं चाष्टधा यस्मात् यशश्चात्ममलापः। मुनीनां न्यस्तदण्डानां शान्तानां समचेतसाम्। अकिञ्चनानां साधूनां यमाहुः परमां गतिं। सत्त्वं यस्य प्रिया मूर्तिर्ब्राह्मणास्तुष्टदेवताः। भजन्त्यनाशिषः शान्ता यं वा निपुणबुद्धयः। त्रिविधा कृतयस्तस्य राक्षसा असुराः सुराः। गुणिन्या मायया सृष्टाः सत्त्वं तत्तीर्थसाधनं। श्रीशुक उवाच। एवं सारस्वता विप्रा नृणां संशयनुत्तये। पुरुषस्य पदाम्भोज सेवया तद्गतिं गताः। सूत उवाच। इत्येतन् मुनितनयास्य पद्मगन्ध पीयूषं भवभयभित्परस्य पुंसः।
सुश्लोकम् श्रवणपुटैः पिबात्यभीक्षणम् पान्थोध्वः भ्रमणपरिश्रमं जहाति। श्रीशुक उवाच एकदा द्वारवत्यां तु विप्रपत्न्याः कुमारकः जातमात्रो भुवं स्पृष्ट्वा ममार किल भारत विप्रो गृहीत्वा मृतकं राजद्वार्युपधायसः इदं प्रोवाच विलपन् नातुरो दीनमानसः। ब्रह्मद्विषः सठ धियो लुब्धस्य विषयात्मनः क्षत्रबन्धो कर्मदोषात् पञ्चत्वं मे गतोर्भकः हिंसाविहारं नृपतिं दुःशीलमजितेन्द्रियं प्रजा भजन्त्यः सीदन्ति दरिद्रा नित्यदुःखिताः। एवं द्वितीयं विप्ररसिस् तृतीयं त्वेवमेव च विसृज्य स नृपद्वारि तां गाथां समगायत। तामर्जुन उपसृत्य कर्हिचित् केशवान्तिके परेते नवमे बाले ब्राह्मणं समभाषत। किंस्वित् ब्रह्मस्त्वन्निवासे इह नास्ति धनुर्धरः राजन्यबन्धुरेते वै ब्राह्मणाः सत्र आसते धनदारात्मजा प्रिक्ता यत्र शोचन्ति ब्राह्मणाः ते वै राजन्यवेषेण नटा जीवन्त्यशुम्भराः। अहं प्रजावां भगवन् रक्षिष्ये दीनयोरिह अनिस्तीर्णप्रतिज्ञोऽग्निं प्रवेक्षे हतकल्मषः। ब्राह्मण उवाच संकर्षणो वासुदेवः प्रद्युम्नो धन्विनां वरः अनिरुद्धो प्रतिरथो नत्रातुं शक्नुवन्ति यत्। तत्कथं नु भवान् कर्म दुष्करं जगदीश्वरैः चिकीर्षसि त्वं बालिस्यात् तन्न श्रद्दधमहे वयम्। अर्जुन उवाच नाहं संकर्षणो ब्रह्मन् न कृष्णः कार्ष्णिरेव च अहं वा अर्जुनो नाम गाण्डीवं यस्य वै धनुः। मावमस्था मम ब्रह्मन् वीर्यं त्र्यम्बकतोषणं मृत्युं विजित्य प्रधने आनेष्ये ते प्रजां प्रभो। एवं विश्रम्भितो विप्रः फाल्गुनेन परन्तप जगाम स्वगृहं प्रीतः पार्थवीर्यं निशामयन्। प्रसूतिकाल आसन्ने भार्याया द्विजसत्तमः पाहि पाहि प्रजां मृत्यो रीत्याहार्जुनमातुरः। स उपस्पृश्य शुच्यम्भो नमस्कृत्य महेश्वरं दिव्यान्यस्त्राणि संस्मृत्य सज्यं गाण्डीवमाददे। न्यरुणत्सूतिकागारं शरैर्नानास्त्रयोजितैः तिर्यगूर्ध्वमधः पार्थश्चकारसरपञ्जरं ततः कुमारः सञ्जातो विप्रपत्न्यारुदन्मुहुः। सद्यो दर्शनमापेदे सशरीरो विहायसा। तदाह विप्रो विजयं विनिन्दन् कृष्णसन्निधौ मौढ्यं पश्यत मेयोऽहं श्रद्दधे क्लीबकथनं न प्रद्युम्नो नानिरुद्धो न रामो न च केशवः। यस्य सेकुः परित्रातुं कोऽन्यस्तदवितेश्वरः। धिगर्जुनं रिसावादं धिगात्मश्लाघिनो धनुः दैवोपसृष्टं यो मौढ्या दानिनी सति दुर्मतिः। एवं सपति विप्ररसौ विद्यामास्थाय फाल्गुनः
ययौ संयमनीमासु यत्रास्ते भगवान् यमः विप्रापत्यमचक्षाणस्तत ऐन्द्रियमगात्पुरीम् आग्नेयीं नैरृतीं सौम्यां वायव्यां वारुणीमथ रसातलं नाकपृष्ठं धिष्ण्यान्यन्यान्युदायुधः ततो लब्धद्विजसुतो ह्यनिस्तीर्णप्रतिश्रुतः अग्निं विवेक्षुः कृष्णेन प्रत्युक्तः प्रतिषेधता दर्शये द्विजसूनुस्ते मावज्ञात्मानमात्मना येते नः कीर्तिं विमलां मनुष्याः स्थापयिष्यन्ति। इति संभाष्य भगवा नर्जुनेन सहेश्वरः दिव्यं स्वरथमास्थाय प्रतीचीं दिशमाविशत् सप्तद्वीपान् सप्तसिन्धून् सप्तसप्तगिरिनथ लोकालोकं तथातीत्य विवेश सुमहत्तमः। तत्रास्वाह सैव्य सुग्रीव मेघपुष्पबलाहकाः तमसि भ्रष्टगतयो बभूवुर्भरतर्षभ। तान् दृष्ट्वा भगवान् कृष्णो महायोगेश्वरेश्वरः सहस्रादित्यसङ्काशं स्वचक्रं प्राहिणोत्पुरः। तमः सुघोरं गहनं कृतं महत् विदारयद्भूरितरेण रुचिसा मनोजवं निर्विविशे सुदर्शनं गुणाच्युतो रामसरो यथा चमुः। द्वारेण चक्रानुपथेन तत्तमः परं परं ज्योतिरनन्तपारं समश्नुवानं प्रसमीक्ष्य फाल्गुनः प्रताडिताक्षो पिदधेक्षिणी उभे। ततः प्रविष्टः सलिलं नभस्वता बलीयसैजद्बृहदूर्मिभूषणं तत्राद्भुतं वै भवनं द्युमत्तमं भ्राजन्मणिस्तम्भसहस्रशोभितम्। तस्मिन् महाभीममनन्तमद्भुतं सहस्रमूर्धन्यफणामणिद्युभिः विभ्राजमानं द्विगुणोल्बणेक्षणं सीताचलाभं सितिकण्ठजिह्वम् ददर्श तद्भोगसुखासनं विभुं महानुभावं पुरुषोत्तमोत्तमं सान्द्राम्बुदाभं सुपिसङ्गवाससं प्रसन्नवक्त्रं रुचिरायते क्षणम्। महामणिव्रातकिरीटकुण्डल प्रभापरिक्षिप्तसहस्रकुन्तलं प्रलम्बचार्वाष्टभुजं सकौस्तुभं श्रीवत्सलक्ष्मं वनमालयावृतम्। सुनन्दनन्द प्रमुखैः स्वपार्षदैः चक्रादिभिर्मूर्तिधरैर्निजायुधैः पुष्ट्या श्रिया कीर्त्यजयाखिलर्धिभिर्निषेव्यमाणं
परमेष्ठिनां पतिं ववन्द आत्मानमनन्तमच्युतो जिष्णुश्च तद्दर्शनजातसाध्वसः तावाह भूमा परमेष्ठिनां प्रभुर्बद्धाञ्जलिसस्मितमूर्जया गिरा द्विजात्मजा मे युवयोर्दिदृक्षुणा मयोपनीता भुवि धर्मगुप्तये कलावतीर्णावनेर्भरासुरान् हत्वेह भूयास्त्वरयेतमन्तिमे पूर्णकामावपि युवां नरनारायणावृषि धर्ममाचरतां स्थित्यै ऋषभौ लोकसङ्ग्रहम् इत्यादिष्टौ भगवतां तौ कृष्णौ परमेष्ठिनाम् ओमित्यानम्य भूमान मादाय द्विजदारकान् न्यवर्ततां स्वकं धाम संप्रहृष्टौ यथागतं विप्राय ददतुः पुत्रान् यथारूपं यथा वयः निशाम्य वैष्णवं धाम पार्थः परमविस्मितः यत्किञ्चित् पौरुषं पुंसां मेने कृष्णानुकम्पिताम् इति दृशान्यनेकानि वीर्याणीह प्रदर्शयन् बुभुजे विषयान् ग्राम्य नीजे चात्युर्जितैर्मखैः प्रववरसाखिलान् कामान् प्रजासु ब्राह्मणादिषु यथा कालं यथैवेन्द्रो भगवान् श्रैष्ठ्यमास्थितः हत्वा नृपानधर्मिष्ठान् घातयित्वार्जुनादिभिः अञ्जसा वर्तयामास धर्मं धर्मसुतादिभिः ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे द्विजकुमारानयनं नामैकोननवतितमोऽध्यायः श्रीकृष्णार्पणमस्तु।